मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमताम्बरिष्ठं वातात्मजं वानरयुधमुख्यं श्रीरामदूतं शिरसा नमामि अञ्जनानन्दनं वीरम् जानकी शोकनाशनं कफीसमक्षहङ् वन्दे लङ्काभयङ्करं गोष्पदीकृतवारासीं मसकीकृतराक्षसं रत्नं वन्दे अनिनात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतीं वन्दे वन्देवानरनारसिंहकगरात् क्रोडास्य वक्त्राञ्चितम् नानालङ्करणं त्रिपञ्चनयनं देदीप्यमानं दीप्यमानं रुचां हस्ताभ्यैरसिखेटपुस्तकसुधाभाण्डां कुशात्रीन्हलं खट्वाङ्गौ परिवृक्षधृत् दश भुजं सर्वारि गर्वापहम् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहम् सीतान्वेषणतत्सरं कपिवरं कोटीन्दुसूर्यप्रभम् लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव विनुतं काकुत्सदूतं भजे बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाद्यं वाक्पटुत्वं च हनुमत्स्मरणाद्भवेत् श्रीसीतासमेत श्रीरामपादसेवा श्री धुरन्धराय नमः श्रीसीता समेत श्रीरामपादसेवा दुरन्धराय नमः जायामी ध्यानं समर्पयामि आगच्छ हनुमद्देवा त्वं सुवर्चलया सहस्रपूजासमाप्तिपर्यन्तं भव सन्निहितो मुदा श्रीहनुमते नमः आवाहयामि आवाहनं समर्पयामि भीमाग्रजमहाप्राज्ञत्वं ममाभिमुखो भव श्रीरामसेवक श्रीमान् जगतां पते हे स्वामिन् स्थिरो भव वरदो भवा सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु देवदेवजगन्नाथ रत्नसिंहासनं तुभ्यं दास्यामि हनुमत्प्रभु श्री आञ्जनीयाय नमः नवरत्नखचितस्वर्णसिंहासनं समर्पयामि योगिध्येयाङ्घ्रिपद्माय जगतां पतये नमः पाद्यं मयार्पितं देव गृहाणपुरुषोत्तमा श्रीवायुपुत्राय नमः पादयोपाद्यं समर्पयामि लक्ष्मणप्राणसंरक्ष सीताशोकविनाशनः गृहाणाज्ञं मया दत्तम् अञ्जनाप्रियनन्दन महाबलाय नमः हस्तयोर्घ्यं समर्पयामि बालाग्रसेतुबन्धाय शदाननवधाय च तुभ्यमाचमनं दत्ता मारुति श्रीरामेष्टाय नमः मुखे आचमनीयं समर्पयामि अर्जुनध्वजसंवासदशाननमदापः मधुपर्कं प्रदर्श्यामि हनुमत्प्रतिगृह्यतां फल्गुणसखाय नमः मधुपर्कं समर्पयामि गङ्गादि सर्वती तेभ्यः समानीतैर्यबोदकैः भवतं स्नायिष्यामि कपिनायकगृह्यतां सिङ्गाक्षाय नमः शुद्धोदकस्नानं समर्पयामि पीताम्बरमिदं तुभ्यम् तप्तहाटकसन्निभं दास्यामि वा नरश्रेष्ठ सङ्गृहाण नमोऽस्तु ते अमितविक्रमाय नमः वस्त्रयुग्मं समर्पयामि ब्रह्मासूत्रमिदं दिव्यं मुक्ता स्वीकुरुष्वाञ्जनीपुत्र भक्तरक्षणतत्परा उधतिक्रमणाय नमः यज्ञोपवीतं समर्पयामि उत्तरीयं तु दास्यामि संसारोत्तारकारणा गृहाणरमया प्रीत्या स्तवतोऽस्मि स्तव पादयोः सीताशोकविनाशकाय नमः उत्तरीयं समर्पयामि भूषणानि महर्षाणि किरीटप्रमुख्याव्यहं तुभ्यं दास्यामि सर्वेश गृहाणकपिनायका लक्ष्मणप्राणदाताय नमः आभरणानि समर्पयामि कस्तूरीकुङ्कुमान्मिश्रं कर्कूरागरुवासितं दशग्रीवदर्पहाय नमः दिव्यश्रीचन्दनं समर्पयामि साबीयानक्षतान् रम्यान् पद्मरागसमप्रभान् अखण्डान् श्री श्रीरामपादसेवा श्रीसीतासमेतश्रीरामपादसेवादुरन्धराय नमः अक्षतान् समर्पयामि रघुनाथाय नाय सीताय पतये नमः रघुनाधाय नाधाय सीताय पतये नमः रघुनाधाय नाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम शरणं भव राम राम श्रीराम राम राबेती மனு மராமோரம சகசிரம தத்துலியம் ராமநரான ஓ மனோயவம் மாருத்துவேகம் जितेन्द्रियं बुद्धिमताम्बरिष्टं वातात्मजं वानरयूधमुख्यं श्रीरामदूतं शिरसा नमामि अञ्जनानन्दनं वीरं जानकी शोकनाशनं वन्दे लङ्काभयङ्करं गोष्पदीकृतवारासीं मसकीकृतराक्षसं रत्नं वन्दे अनिनात्मजं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिम् ष्पवारि परिपूर्णलोचनं मारुतीं नमतराक्षसान्तकम् वन्देवानरनारसिंहकगरात् क्रोडास्य वक्त्राञ्चितं नानालङ्करणं त्रिपञ्चनयनं देदीप्यमानं दीप्यमानं रुचाम् हस्ताभ्यैरसिखेटपुस्तकसुधाभाण्डं कुशाद्रीन्हलं खट्वाङ्गौपनिवृक्षधृत् दश दशभुजं सर्वारि गर्वापहम् सर्वारिष्टनिवारकं शुभकरं पिङ्गाक्षमक्षापहम् ीतान्वेषण तत्सरं कपिवरं सूर्यप्रभं। लङ्काद्वीपभयङ्करं सकलदं सुग्रीवसम्मानितं देवेन्द्रादिसमस्तदेव विनुतं काकुत्सदूतं भजे बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाद्यं वाक्पटुत्वं च हनुमत्स्मरणाद् श्रीसीतासमेत श्रीरामपादसेवा श्रीरामपादसेवाधुरन्धराय नमः श्रीसीता समेत श्रीरामपादसेवा दुरन्धराय नमः जायामि ध्यानं समर्पयामि आगच्छ हनुमद्देवा त्वं सुवर्चलया सहस्रपूजासमाप्तिपर्यन्तं भव सन्निहितो मुदा श्रीहनुमते नमः आवाहयामि आवाहनं समर्पयामि भीमाग्रजमहाप्राज्ञत्वं ममाभिमुखो भव श्रीरामसेवक श्रीमान् प्रसीदजगतां पते हे स्वामिन् स्थिरो भव वरदो भवा सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु देवदेवजगन्नाथ रत्नसिंहासनं तुभ्यं दास्यामि हनुमत्प्रभु श्री आञ्जनीयाय नमः नवरत्नखचितस्वर्णसिंहासनं समर्पयामि योगिध्येयाङ्घ्रिपद्माय जगतां पतये नमः पाद्यं मयार्पितं देव गृहाणपुरुषोत्तमा श्रीवायुपुत्राय नमः पादयोपाद्यं समर्पयामि लक्ष्मणप्राणसंरक्ष सीताशोकविनाशनः गृहाणाज्ञं मया दत्तम् अञ्जनाप्रियनन्दन महाबलाय नमः हस्तयोर्घ्यं समर्पयामी बालाग्रसेतुबन्धाय शताननवधाय च तुभ्यमाचमनं दत्ता प्रतिगृह्णाश्वीमारुती श्रीरामेष्टाय नमः मुखे आचमनीयं समर्पयामि अर्जुनध्वजसंवास दशाननमदापः मधुपर्कं प्रदर्श्यामि हनुमत्प्रतिगृह्यताम् सखाय नमः मधुपर्कं समर्पयामि गङ्गादि सर्वती तेभ्यः समानीतैर्यवोदकैः ते भवतं स्नायिष्यामि कपिनायकगृह्यतां सिङ्गाक्षाय नमः शुद्धोदकस्नानं समर्पयामि पीताम्बरमिदं तुभ्यं तप्तहातकसन्निभं दास्यामि वानरश्रेष्ठ सङ्गृहाण ते अमितविक्रमाय नमः वस्त्रयुग्मं समर्पयामि ब्रह्मासूत्रमिदं दिव्यं मुक्ता दामोपशोभितं स्वीकुरुष्वाञ्जनीपुत्र भक्तरक्षणतत्परा उदतिक्रमणाय नमः यज्ञोपवीतं समर्पयामि उत्तरीयं तु दास्यामि संसारोत्तारकारणा गृहाण रमया प्रीत्या स्तवतोऽस्मि स्तव पादयोः सीताशोकविनाशकाय नमः उत्तरीयं समर्पयामि भूषणानि महर्षाणि किरीटप्रमुख्याव्यहं तुभ्यं दास्यामि सर्वेश गृहाणकपिनायक लक्ष्मणप्राणदाताय नमः आभरणानि समर्पयामि मिश्रं कर्पूरागरुवासितं दशग्रीवदर्पहाय नमः दिव्यश्रीचन्दनं समर्पयामि ीयानक्षतान् रम्यान् पद्मरागसमप्रभान् अखण्डान् खण्डितद्वान्तस्वीकुरुष्वदयानिधि श्रीरामपादसेवा श्रीरामपादसेवादुरन्धराय नमः अक्षतान् समर्पयामि रघुनाधाय नाधाय सीताय पतये नमः रघुनाधायनाधाय सीताय पतये नमः रघुनाधाय नाधाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम शरणं भव राम राम श्रीराम राम रावेती रमेरामि मनुरमी सहस्रनाम तत्तुल्यं रामनामवराननी ॐ शान्ति शान्ति शान्तिः